नमो रत्नत्रयाय आकाशधातु पर्यन्ते स्थिताय सर्वप्राणि नमो ते उत्तमनाथ प्राप्नुवन्ति विचिन्तये तेषामेव चार्थेन शुद्धचर्या करोम्यहम्। आबोधो शरणयामि बुद्धधर्म गणोत्तम बोधिचित्ता करोम्येषं सोपरार्थना प्रसीदये। आबोधो शरणयामि बुद्धधर्म गणोत्तम बोधिचित्ता करोम्येषं सोपरार्था प्रसीदये। आबोधो शरणयामि बुद्धधर्म गणोत्तम बोधिचित्ता करोम्येषं सोपरार्था प्रसीदये। नमो बुद्धाय नमो धर्माय नमो संघाय नमो नमः। समुद्गतं भूतं दानबलादिकं दानरसिंह दानबलस्ति च श्रूयन्ति शब्दं कारुण्य कस्य पुरे परमेशन्तं शिलाबलेन समुद्गतं भूतं शिलाबलादिकं दानरसिंह शिलाबलस्ति च श्रूयन्ति शब्दं कारुण्य कस्य पुरे परमेशन्तं शान्ति बलेन समुद्गतं भूतं शान्ति बलादिकं दानरसिंह शान्ति बलसि च श्रूयन्ति शब्दं कारुण्य कस्य पुरे परमेशन्तं वीर्य बलेन समुद्गतं भूतं बीज बलादिकं दानरसिंह बीज बलसि च श्रूयन्ति शब्दं कारुण्य कस्य पुरे परमेशन्तं ध्यान बलेन समुद्गतं भूतं ध्यान बलादिकं दानरसिंह ध्यान बलसि च श्रूयन्ति शब्दं कारुण्य कस्य पुरे परमेशन्तं प्रज्ञा बलेन समुद्गतं भूतं प्रज्ञा बलादिकं दानरसिंह प्रज्ञा बलसि च श्रूयन्ति शब्दं कारुण्य कस्य पुरे परमेशन्तं। इति श्री शाक्यबुद्धमुनिवराकस्य दशपारमिता स्तोत्रं समाप्तम्। बुद्धं त्रैलोक्यनाथं सुरनरनमितं पारसंसारतीरं तीराङ्गं वेगवन्तं सकलगुणनिधि धर्मराजाभिषेष्ठं तृष्णामोहन्धकारं कलिकुलसहरं कामलोभादिवस्त्रं तं वन्दे शाक्यसिंह प्रणमितशिरसा सर्वकालं नमामि। समोघनाटं करुणासिंहासम् अमोघपासनामाना लोकनाथं नमाम्यहम्। वरदकमले विशालाक्षी त्रैलोक्याधिपति प्रभु रक्तवर्ण महासन्तं श्रीलोकनाथं नमामि। नमो बुद्धाय नमो धर्माय नमो संघाय नमो नमो देवोय सर्वदीक्षान्तं दीपोजाला समुत्पतौ कल्याणे प्रशशान्तं सर्वज्ञानं प्रसिद्धयो आदौ कल्याणं मध्ये कल्याणं पयो वसन्त कल्याणं स्वरं स्वव्यञ्जलं केवलं परिपूर्णं परिशुद्धं पर्यवदाता ब्रह्मचर्य सम्प्रकाशयति नमो नमः बुद्धाय नमो धर्माय नमो संघाय नमो नमः श्रीयतुयस विसमृतो चिन्ते सायतु मे मनसा तपवान् तेन सखड्गति जन्तुरसेखं पवतो भुवने यातो वासम् अधितानग्राप्रटुपन्ना सकलधर्मराजा गुधर्मयासिन विजात धर्मयासिन ओम वज्रसत्व समये मनुपालय वज्रसत्व तेन प्रतिष्ठितो मे भव सुतशो मे भव सुपोषो मे भव अनुरत मे भव सर्वसिद्धि मे प्रयञ्च सर्वकर्म सुच मे चित्ते श्रिय कुरु हुं हा हा। ओ भगवान सर्वतथागत वज्र मामे मुञ्च वज्री भव महासमये सतो ये धर्मा हेतुभावा हेतुतेषां तथागत एवं निशान्तं यो निरुद्यगुं वादी महाश्रृणु।